सर्वेषां सम्भाषणशिबिरे स्वागतम्। सर्वेषां सम्भाषणशिबिरे स्वागतम्। धन्यवादः। धन्यवादः। संस्कृतसम्भाषणशिबिरम् इत्युक्ते वयम् आरम्भतः संस्कृतेन सम्भाषणप्रयत्नं कुर्मः। सत्यम्? अस्तु अस्तु, तर्हि आरम्भं कुर्मः। सर्वप्रथमम् अस्माकं परिचयः भवतु। परिचयः भवतु। मम नाम विक्रान्तः। मम नाम विक्रान्तः। वेदमहोदयं पृच्छामि। वेदमहोदय, भवतः नाम किम्? भवतः नाम किम्? मम, वेदमहोदय वदतु। मम, मम नाम वेद। उत्तमम् उत्तमं। पुनरेकवारं वदतु। मम नाम विक्रान्तः, भवतः नाम किम्? मम नाम वेद। नाम किम्? मम नाम वेद इति वदतु। मम नाम वेद। उत्तमम् उत्तमम्। इदानीं फणिजी, फणिमहोदय, भवतः नाम किम्? मम नाम फणिकुमारशर्मः। पुनरेकवारं। मम नाम फणिकुमारशर्मणः। अस्तु, उत्तमम्। अस्तु, महिला अस्ति चेत् प्रश्नः कः? अत्र पुरुषद्वयं, महिलायाः कृते कः प्रश्नः? अतः वयम् एकवारं वदामः। वेदमहोदय, फणिजी, शृणोतु। महिला अस्ति, चिन्तयतु, महिला अस्ति, तर्हि वयं पृच्छामः, भवत्याः नाम किम्? महिला अस्ति, वदन्तु, भवत्याः नाम किम्? उत्तमं। वेदजी, भवत्याः नाम किम्? उत्तमं। चिन्तयतु, अहमेका महिला अस्मि, मम नाम भवत्याः नाम किम्? मम नाम सुशीला। एकवारं पृच्छतु, प्रश्नं पृच्छतु, भवत्याः नाम किम्? मम नाम सुशीला। मम नूतनः छात्रः, नमो नमः। भवता रामचन्द्रजी, रामचन्द्रजी, नमस्कार। नमस्कार। कैन यू हेयर मी? कैन यू हेयर मी रामचन्द्रजी? मम नाम रामचन्द्र। उत्तमं। भवतः नाम रामचन्द्रः, भवतः नाम वेदः, भवतः नाम फणिकुमारः। अस्तु, मम नाम विक्रान्तः। मम नाम विक्रान्तः। मम प्रियः विषयः संस्कृतम्। मम प्रियः विषयः संस्कृतम्। वेदजी, भवतः प्रियः विषयः कः? मम प्रिय विषय संस्कृतम्। कदाचित् गणितं भवेत्, विज्ञानं भवेत्, मम प्रियः विषयः संस्कृतं, भवतः प्रियः विषयः कः? मम तः प्रियः विषयः कः? न, कः न, उत्तरं वदतु। अहं प्रश्नं पृच्छामि, भवान् उत्तरं वदतु। यु आन्सर् इट्। मम प्रियः विषयः संस्कृतं, भवतः प्रियः विषयः कः? मम प्रिय विषय कंप्यूटर साइंस। कंप्यूटर साइंस, अस्तु, योग्यं भवतु। मध्ये मध्ये इंग्लिश हिंदी भवति चिंता नास्ति, दोषः भवतु। फणिजी, भवतः प्रियः विषयः कः? फणिजी वदतु। मम प्रिय विषय, मम प्रियः विषयः, मम प्रिय विषयः भौतिकविज्ञानः। किम्? भौतिकविज्ञानं, फिजिक्स्। उत्तमम् उत्तमम्। रामचन्द्रजी, रामचन्द्रजी, भवतः प्रियः विषयः कः? मम तः प्रियः विषयः संस्कृत। उत्तरं वदतु। मम तः प्रियः विषयः न, वदतु, मम, रामचन्द्रजी वदतु, मम, मम प्रियः विषयः, मम प्रियः विषयः किम्? उत्तरं वदतु, किम्?
भूगोलं वा किम् मम प्रियतः विषयः शास्त्रीयसङ्गीतम् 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 ओहो बहु उत्तमं भवान् गायकः वा अस्तु नो नो इदानीम् अहं प्रत्येकं प्रश्नं पृच्छामि हा प्रथमं फनीजी भवान् वदतु भवतः प्रिया देवता का भवतः प्रिया देवता का प्रिया देवता अम्बा अम्बा अस्तु रामचंद्रजी हाँ भवतः प्रियं फलं किम् प्रियं फलं किम् मम प्रियतः प्रियं फलं प्रियं फलं इंग्लिश मध्ये वदतु चिंता नास्ति किम् एप्पल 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 वदतु सेवफलं सीमफलं हाँ पूर्ण वाक्य वदतु मम प्रियं फलं सेवफलं मम प्रिय फलं सीमफलं उत्तम हाँ वेद वेद जी पुनः एकवारं भवतः प्रियं पुष्पं किम् मम प्रियं पुष्पं कमलं कमलं ओहो उत्तमम् अस्माकं राष्ट्रियं पुष्पं प्रियपुष्पं प्रियपुष्पं वा प्रियं पुष्पं हाँ मम प्रियं पुष्पं प्रियं पुष्पं भवतः पुत्रः वा नाम भवतः नाम किं वदति वा मम नाम मम नाम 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 कार्तिकेयः कार्तिकेयः गजाननस्य बन्धुः उत्तमम् उत्तमम् हा रामचन्द्रजी भवतः अभिनेता कः अभिनेता एक्टर् प्रियः अभिनेता कः मम प्रियम् अभिनेता मोहनलाल प्रियः अभिनेता वदतु प्रियः अभिनेता मम प्रियः अभिनेता मोहनलाल कः मोहनलाल ओ उत्तमं हा वेदजी वदतु भवतः प्रिया अभिनेत्री का मम प्रिया अभिनेत्री अभिनेत्री माधुरी दीक्षित माधुरी दीक्षित उत्तमं मम प्रिया प्रिया अभिनेत्री माधुरी दीक्षित उत्तमं हा फनीजी एकं वदतु पाठशाला मध्ये भवतः प्रियः शिक्षकः कः बाल्यकाले भवतः प्रियः शिक्षकः कः पाठशाला मध्ये मम प्रियः शिक्षकः अनुराग कुमार ओ उत्तमं रामचन्द्रजी अनुराग कुमारः हा अस्तु रामचन्द्रजी भवतः प्रियं पुस्तकं किं प्रियं पुस्तकं मम प्रियं पुस्तकं भगवद्गीता भगवद्गीता ओहो उत्तमं श्रीकृष्णेन कथिता भगवद्गीता अस्तु वेदजी भवतः प्रियं नाटकं किं प्रियं नाटकं किं नाटकं हा प्रियं नाटकं मम प्रियं नाटकं शर्लाक होम्स अस्तु उत्तमम् उत्तमम् अस्तु अस्तु अग्रे गच्छामः एकवारम् अभ्यासं कुर्मः पुरुषस्य कृते प्रश्नः भवतः नाम किं वदन्तु भवतः नाम किं भवतः नाम किं रामचन्द्रजी भवतः नाम किं महिला अस्ति महिला तर्हि भवत्याः नाम किं भवत्याः नाम किं नाम किं सर्वे वदन्ति वा रामचन्द्र भवत्याः नाम किं भवत्याः किं नाम किं इदानीं लेखनं मास्तु रामचन्द्रजी
वदामः सम्भाषणं मम नाम विक्रांतः मम नाम विक्रांतः अहम् शिक्षकः अहम् शिक्षकः अस्तु वेदजी शराय से भवान् कः मम प्रोजेक्ट मैनेजर मैनेजर अस्ति मैनेजर वा प्रोजेक्ट मैनेजर भवान् कः हाँ प्रोजेक्ट मैनेजर मम प्रोजेक्ट मैनेजर न अहम् अहम् परन्तु अहम् प्रकल्प प्रबंधकः मैनेजर इत्युक्ते प्रबंधकः भवति अहम् प्रकल्प प्रबंधकः उत्तमम् उत्तमम् इदानीं चिन्तयन्तु अस्माकं महत्वाकांक्षा पूर्णा जाता यथा मम महत्वाकांक्षा अहम् लेखकः फनी जी भवान कह अहम् अहम् अध्यापकः अध्यापकः अस्तु रामचंद्र जी भवान कह भवान कह भिन्नम उत्तरं वदतु भिन्नम् गायकः शिक्षकः लेखकः विमानचालकः वा प्रधानमंत्री वा मुख्यमंत्री वा अहम् शिक्षकः शिक्षकः अस्तु वेदजी भवान कः अहम् योगी ओहो योगी पुरुषः वा उत्तम उत्तम आनन्दस्य शिष्यः अस्तु तर्हि अस्माकं पोस्ट् पदं भवति खलु पदं तस्य कृते प्रश्नः भवान् कः सर्वे वदन्तु भवान् कः भवान् कः भवान् कः भवान् कः भवान् कः महिला अस्ति चेत् भवती का भवान् कः भवती का भवती कः तत्र कदाचित् लेखिका गायिका नर्तकी शिक्षिका अध्यापिका इति उत्तरं भवेत् अस्तु तर्हि स्वविषये वयं वाक्यद्वयम् इदानीं मम नाम विक्रांतः अहं शिक्षकः वाक्यद्वयं वदन्ति वा सर्वे एकैकः ध्वनिजी वदतु मम नाम फणिकुमार शर्मा है अध्यापकः उत्तमं रामचंद्र जी मम नाम रामचंद्र शर्मनः रामचंद्र जी अहम् मार्केटिंग प्रोफेसर वदतु हाँ वेदजी वदतु मम नाम वेद प्रकाशः अहम् प्रकल्प प्रबंधकः हाँ अग्रे गच्छामः अहम् पनवेल नगरे वसामि अहम् पनवेल नगरे वसामि पनवेल ग्रामस्य नाम अस्ति पनवेल नगरे अहम् वसामि पनिजी भवान् कुत्र वसति अहम् बेंगलुरु नगरे वसामि उत्तमं रामचंद्र जी भवान् कुत्र वसति अहम् पनवेल नगरे वसामि अहम् बेंगलुरु नगरे वसामि उत्तमं वेद जी अहम् बेंगलुरु नगरे वसामि सर्वे बेंगलुरु मध्ये एव वा उत्तमम् अहम् पनवेलनगरे वसामि किन्तु अहम् मूलतः रत्नागिरीतः
अहम मूलतः रत्नागिरीतः फनी जी भवान मूलतः कुतः वयम मूलतः आंध्र प्रदेश तः आंध्र प्रदेश प्रदेश मध्ये एलूरु ग्रामे एलूरु ग्रामतः या रामचंद्र जी भवान कुतः मम आंध्र प्रदेश अहम इति वदतु अहम आंध्र प्रदेश अहम आंध्र प्रदेश कह कह वेद जी अहम बिहार कह कुतः वेद जी कुतः बिहार बिहार कह हाँ अस्तु अहम पाठशाला मध्ये कार्यम करोमि अहम पाठशाला मध्ये कार्यम करोमि फनी जी भवान कुत्र कार्यम करोति कार्यालये वित्तकोशे व कुत्र अहम अरिष्टा नेटवर्क्स कार्यालये कार्यालये कार्यम करोमि कार्यम करोमि फनी जी वदतु कार्यम करोमि करोमि अहम अरिष्टा नेटवर्क्स कार्यालये कार्यम करोमि उत्तमम् रामचंद्र जी अहम किरुसा में कार्यम करोमि किम उधर एक बार किरुसा संस्था अस्ति वा संस्था किरुसा ओ किरुसा संस्था में कार्यम मध्ये संस्था मध्ये कार्यम करोमि करोमि उत्तमम् वेद जी हाँ वेद जी अहम थियोरम नेटवर्क्स मध्ये कार्यम करोमि करोमि अहम थियोरम नेटवर्क करोमि संस्था मध्ये करोमि संस्था मध्ये कार्यम करोमि इति शक्यते अहम थियोरम नेटवर्क्स संस्था मध्ये कार्यम करोमि करोमि उत्तमम् संगीतम मम अतीव प्रियम संगीतम मम अतीव प्रियम फनी जी भवतः अतीव प्रियम किम संगीतमेव हां संगीतमेव संगीतमेव अस्तु वदतु संगीतम मम अतीव प्रियम संगीतम मम अपि अतीव प्रियम मम रामचंद्र जी संगीतम मम अतीव प्रियम संगीतमेव वेद जी तो शास्त्रीय गायक संगीतम मम अतीव प्रियम संगीतम मम अतीव प्रियम इदानीं स्व विषये संगीत मम वयं बहु किमपि जानीमः मम नाम विक्रांतः अहम शिक्षकः मम प्रियः विषयः संस्कृतं मम प्रिया देवता लक्ष्मीः मम प्रियं पुस्तकं भगवद्गीता अहं मूलतः पनवेलतः अहं पनवेलनगरे वसामि अहं पाठशाला मध्ये कार्यं करोमि संगीतं मम प्रियं स्वविषये वयं संस्कृतेन वाक्यानि वदामः बहु उत्तमम् अस्माकम् आरम्भः उत्तमः सत्यं खलु इदानीं वस्तुपरिचयं कुर्मः अहं वस्तु दर्शयामि तस्य संस्कृतं नाम वदामि सर्वे द्विवारं तद् नाम वदन्तु वस्तु दर्शयामि तस्य नाम वदामि सर्वे द्विवारं वदन्तु अस्तु चमसः
चषकः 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 योग्य चमचः कंसः पुनर्वदतु कंसः कौंचः कंसः स स कंसः कंसः वेंकट जी कंसः कंसः सुनेगा चमसः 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 चषकः चमचः चमचः चषकः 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 कंसः चषकः कंसः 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 दर्पणः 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 दन्तकूर्चः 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 प्रातःकाले उपयोगः भवति दन्तकूर्चः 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 वर्णकूर्चः वर्णकूर्चः वर्ण वर्णकूर्चः कलर् वर्णकूर्चः वस्त्रकूर्चः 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 कूर्च इत्युक्ते ब्रश् करेक्ट् दन्तकूर्चः दन्तकूर्चः कूर्च ब्रश् वर्णकूर्चः वर्णकूर्चः वस्त्रकूर्चः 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 दन्तफेनः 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 उत्तमं दन्तफेनः दन्तफेनः चलभाषः चलभाषः चलभाषकः चलभाषः चलभाषः भाषः मोबाइल दूरवाणी दूरवाणी अथवा चलभाषः चलभाषा चलभाषः अनेके शब्दाः सन्ति चलभाषा चलभाषा करदीपः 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 रामचन्द्र जी करदीपः दीपः घनस्यूतः स्यूतः घनस्यूतः परस्यूतः धनस्यूतः घनस्यूतः करस्यूतः अथवा धन धनस्यूतः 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 फेनकम् फेनकम् वस्त्रफेनकम् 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 रामचन्द्र जी वेद जी वस्त्रफेनकम् वेद जी वस्त्रफेनकम् वनकम् स्नानफेनकम् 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 कङ्कणम् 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 करवस्त्रम् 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 कङ्कणवस्त्रम् कङ्कतम् कङ्कणम् कङ्कतम् कङ्कटम् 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 पुष्पम् पुष्पम् कङ्कटम् पुष्पम् किमस्ति पुष्पम् पुष्पम् कृत्रिमपुष्पम् अस्ति नैसर्गिकपुष्पं न कृत्रिमपुष्पम् कृत्रिमपुष्पम् भवनम्
भवनम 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 थालिका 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 सुवासकम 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 अंकनी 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 लेखनी लेखनी वर्णलेखनी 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 योजिनी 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 स्टेपलर तांद्रमुद्रिका तांद्रमुद्रिका चांद्रमुद्रिका तांद्रमुद्रिका चांद्रमुद्रिका पेटिका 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 छुरिका पेटिका छुरिका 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 कूपी सूची कूपी कूपी हाँ कूपी क कमल प पुष्प कूपी कूपी बॉटल जलकूपी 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 मापिका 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 अग्निपेटिका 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 अग्निशलाका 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 कंदुकः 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 इच्छति वा कंदुकम् इच्छति वा पुत्रः कंदुकः कंदुकः कंदुकम् कंदुकः कंदुकः अस्तु तर्हि कूपी अस्ति कूपी अस्ति अस्ति जलम् अस्ति नास्ति जलम नास्ति कूपी अस्ति जलम नास्ति कूपी अस्ति परंतु अस्ति कूपी अस्ति जलम नास्ति कूपी अस्ति जलम नास्ति इदानीं वाक्यं वदन्तु अस्ति किं किं अस्ति किं किं नास्ति व चिन्तनं कृत्वा वाक्यं वदन्तु अस्ति नास्ति कूपी अस्ति जलं नास्ति उत्तमं सत्यं पुस्तकम् अस्ति अक्षराणि नास्ति पुस्तकम् अस्ति अक्षराणि नास्ति अक्षराणि न अक्षरं नास्ति इति वदतु अक्षरं नास्ति रामचन्द्रजी विचारं विचारः अस्ति रामचंद्र जी विचार अस्ति वाक्य विचार अस्ति वाक्य सूर्य अस्ति वा नास्ति नास्ति चंद्र अस्ति वा अस्ति अत्र महाराष्ट्रे नास्ति महाराष्ट्रे वृष्टि पर्जन्य अस्ति बेंगलुरु मध्ये पर्जन्य अस्ति वा अस्ति वृष्टि पर्जन्य पर्जन्य नास्ति चंद्रः अस्ति हां अस्ति अस्ति चंद्रः अस्ति हां पर्जन्य अस्ति वा हां वृष्टि नास्ति पर्जन्य नास्ति चंद्रः अस्ति चंद्रः अस्ति उत्तमम्
हाँ वेदजी वदति वाक्यम अस्ति नास्ति अस्तु सर्वे संस्कृत प्रेमिणः वा सर्वे संस्कृत प्रेमिणः अस्ति हाँ हाँ अग्रे अग्रे गच्छामः हाँ सर्वे संस्कृत प्रेमिणः वा आम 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 तुमने संस्कृत जाना दिए शा आम इतने यस हो आम वरन्तु आम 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 सर्वे सज्जनः वा सज्जनः वा सर्वे सज्जनः गुड ट्रिपल आम वरन्तु आम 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 रात्रि समयः वा आम आम कूपी वा एषा कूपी वा हाँ जलकूपी एषः दन्तकूर्चः वा हाँ वस्त्रकूर्चन न वक्तव्यं न न न एषः दन्तकूर्चः वा न न न एषा मापिका वा आम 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 एषा अंकनी वा न न न अंकनी वा रामचंद्र जी चिंतयति न न एषा छुरिका वा आम आम छुरिका अस्ति तर्हि अस्ति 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 नास्ति आम आम न न न न अस्तु इदानीं वयं पुनः स्मारणं कुर्मः रिविजन कुर्मः पुनः स्मारणं स्मारणं रिविजन भवतः नाम किम् मम नाम वेदप्रकाशः रामचंद्र जी अहं शिक्षकः भवान् कः मम मार्केटिंग अहम् अहम् किम कहा शब्द आयव्यय आयव्यय कुशलः कुशलः हां फनी जी भवान मूलतः कुतः अहम मूलतः आंध्र प्रदेश से हैं वेद जी भवतः प्रिया कला का भवतः प्रिया कला का मम प्रिय कला संगीतम संगीतम अस्तु इदानीं संख्यां वदामः संख्यां संस्कृते संख्याः अपि सन्ति तर्हि अहं वदामि सर्वे अनुवदन्तु एकम वदतु एकम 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 द्वे द्वे एकम द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च चत्वारि पञ्च पञ्च षड् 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 सप्त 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 अष्ट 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 नव नव दश नव दश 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 उत्तमम् इदानीं एकतः दशपर्यन्तम् एकं द्वे त्रीणि चत्वारि एकं षड् सप्त अष्ट नव दश एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश रामचन्द्रजी एकं द्वे त्रि त्रीणि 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 चत्वारि चत्वारि पञ्च षट् सप्त अष्ट नव दश वेदजी एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्तम अष्ट नव दश
उत्तम उत्तम अस्त उत्तम तरी अद वयम किं किं पठितवन्त स्वपरिचय वदाम अहम प्रथम वदा अनंतर एकैक वदतु मम नाम विक्रांत अहम शिक्षक अहम पनवेल नगरे वसामि अहम पाठशाला मध्ये कार्यं करोमि अहम मूलतः रत्नागिरीतः एकैक वदतु इदानीं कुमारशर्मा अहं बेङ्गलूरुनगरे वसामि अहम् अरिष्टा नेट्वर्क्स् कार्यालयमध्ये कार्यं करोमि अहं मूलतः आन्ध्रप्रदेशतः भवतः प्रियं किं सङ्गीतं मम प्रियं चित्रकला मम प्रियं मम किम् इङ्ग्लिश् मध्ये वदतु मम धावनं प्रियं वा धावनं भवान् धावति वा भावनम् अस्ति वा किम् अस्तु मम गिर्यारोहणं प्रियं गिर्यारोहणं प्रियं मम मम लेखनं प्रियं लेखनं प्रियम् अस्तु रामचन्द्रजी वदतु मम नाम रामचन्द्रः मम बेङ्गलूरुनगरे वासरे अहं बेङ्गलूरुनगरे वासरे वसामि मम किलूसा कार् मध्ये कार्य मम न अहं किलूसा मध्ये संस्था मध्ये संस्था मध्ये कार्य संस्था मध्ये कार्यं करोमि उत्तमं मम मूलतः कुतः मनम् अहम् आन्ध्रप्रदेश मूलतः आन्ध्रप्रदेशतः मूलतः आन्ध्रप्रदेशतः आन्ध्रप्रदेशतः भवतः प्रियं किं महतः प्रियं शास्त्रीयसङ्गीतं मम प्रियं मम प्रियं शास्त्रीयसङ्गीतम् उत्तमं वेदजी वदतु मम नाम वेदप्रकाश अहं बेङ्गलूरुनगरे वसामि अहं प्रकल्पप्रबन्धकः उत्तमम् अहं थियोरम नेटवर्क संस्था मध्ये कार्यं करोमि मम प्रिय संगीत मम प्रिय फलम आम मम प्रिय फलम आम प्रिय फलम केवलं नाम न मम प्रियं फलम मम प्रियं फलम आम आम्रफलम आम्रफलम मैंगो आम्रफलम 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 उत्तमं तर्हि स्वविषये प्रथमदिने संस्कृतसम्भाषणस्य प्रथमदिने वयं स्वविषये दशवाक्यानि इदानीं वदामः इदानीं सर्वे लेखनं कुर्वन्तु अनन्तरं दशवाक्यानि स्वपरिचयविषये दशवाक्यानि लिखामः अस्तु तर्हि इदानीं समारोपं कुर्मः
समारोपे शान्तिमन्त्रं वदामः शान्तिमन्त्रं अहं वदामि सर्वे अनुवदन्तु हस्तौ योजयन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे सन्तु निरामयाः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् धन्यवादाः पुनर्मिलामः पुनर्मिलामः धन्यवादः धन्यवादः पुनर्मिलामः पुनर्मिलामः पुनर्मिलामः